हरे कृष्णा। आज बहुत ही महत्वपूर्ण दिन है। आज गीता जयंती है और आज ही के दिन भगवान श्री कृष्ण ने श्रीमद् भगवत गीता अर्जुन को बोली थी। तो अब मैं प्रयास करूंगा कि श्रीमद् भगवत गीता के 18 अध्यायों का पाठ करूं। और हो सकता है बीच में कुछ त्रुटियां हो जाएं, लोग बोलने में कुछ गलती हो जाए, लेकिन मैं भगवान श्री कृष्ण से ये प्रार्थना करता हूँ कि आप मेरे इस प्रयास से प्रसन्न हो। जो मेरा प्रयास है वह उसको आप देख के संतुष्ट हो। तो अब मैं श्रीमद् भगवत गीता के श्लोकों का पाठ करूंगा, 18 अध्यायों का। और हो सकता है बीच बीच में मीटिंग एंड हो जाए, कि टाइम लिमिट रहती है, तो मैं ऑफ रिकॉर्डिंग ऑफ ऑन ऑफ करके ऐसे करके सब जोड़ जाड़ के वीडियो फिर यूट्यूब पे डालूंगा। ठीक है, तो अब मैं शुरू करता हूँ। तो भगवत गीता यथारूप कुरुक्षेत्र के युद्ध स्थल में सैन्य निरीक्षण, ये पहला अध्याय है। पहला श्लोक। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे संवेतायुत्सवः मामकः पाण्डवाश्चैव किम् अकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यम् उपसङ्गम्य राजा वचनमब्रवीत् पश्यतां पाण्डुपुत्राणाम् आचार्य महतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि व्यूधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टा ये तानि बोधा द्विजोत्तमा नायका मम सैन्यस्य संगार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु इदं तेषां बलं भीमाभिरक्षितम् अन्येषु च सर्वेषु यथा भागमवस्थिताः भीष्मम् एवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धा पितामहः सिंहनादं विनोदच्चै शङ्खं दद्मो प्रतापवान् तथा शङ्काश्च भैर्यश्च पणवानक गोमुखाः सहसेवाभ्यनन्त स शब्दस्तुमुलोऽभवत् तथा श्वेतैर्हयैर्युक्ते महती सन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यो शङ्खौ प्रदद्मधुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्माविर्कोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काशश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्विकश्चाप्यराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहु शङ्खान् दद्मः पृथक् पृथक् सघोषो धातराष्ट्राणां हृदयानि विदारयत् नभश्च पृथ्वीं चैव तुमुलो अभ्यनुनादयन् अथा व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदम् आह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थाप्य मे अच्युता यावदेतान् निरीक्ष्येऽहं योद्धुकामान् अवस्थितान् कैर्मया सा योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानमेक्षेऽहं य एते अत्र समागताः धातराष्ट्रास्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापित्वा रथोत्तमम् भीष्मद्रोणप्रमुक्तः सर्वेषां च महिष्यताम् उवाच पार्थ पश्येतान् संवेतान् कुरुनिति तत्र पश्यति स्थितान् पार्थः पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सहोदरश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धुन् अवस्थितान् कृपया पर्याविष्टो विषीदन् इदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं सुजनं कृष्ण
युत्सुं समुपस्थितं सिन्दन्ति मम गात्राणि मुखं च परिशुष्यति वेपतश्च शरीरे मे रोमहर्षश्च जायते गाण्डिवं संसृते हस्तात् त्वक्चैव परिदह्यते न च शक्नोमि अवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थकाङ्क्षितं नो राज्यं भोगः सुखानि च त इमे अवस्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्यः पितरः पुत्रास्तथैव च पितामहः मातुलः श्वशुरः पौत्रः श्यालः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नोतीपि मधुसूदन अपि त्रैलोक्यराजस्य हेतुः किं नु महि कृते निहत्य धातराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापम् एव श्रयेदस्मान् अत्वेतान् आततायिनः तस्मान्नार्ह वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप एते न पश्यन्ति लोभोपतचेतसः कुलक्षयं कृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयम् अस्माभिः पापादस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः धर्मे नष्टे कुलं कृत्स्नम् अभिभवत्य उत अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासि वार्ष्णेया जायते वर्णशङ्करः शङ्करो नरका एव कुलघ्नानां कुलस्य च पतन्ति पितरो हि येषां लुप्तपिण्डोदकक्रियाः दोषैरेतः कुलघ्नानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्मः कुलधर्मः शशाश्वतः उत्सन्कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्य अनुशुश्रुमा अहो बत महत्पापं कर्तुमवसुता भयं यद्राज्यसुखलोभेन हन्तुं स्वजनम् उद्यताः यदि माम् अप्रतीकारम् यदि माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसर्ज्य सशरं चापं शोकसंविघ्नमानसः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। ये पहला अध्याय समाप्त हुआ। दूसरा अध्याय। श्रीमद् भगवद गीता अध्याय 2। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यं जुष्टम् अस्वर्गम् अकीर्तिकर्म अर्जुन क्लैब्यं मा समगमः पार्थ न तत्तव उपपद्यते शूद्रं हृदय दौर्बल्यं त्यक्तो दुष्ट परन्तप अर्जुन उवाच कथं भीष्मम् अहं सङ्ख्ये द्रोणं च मधुसूदनः इषुभिः प्रतियोत्स्यामि पूजाहारपरिसूदन गुरून् अहत्वा हि महानुभावान् श्रेयो भुङ्क्तिं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरून् इहैव भुञ्जीय भोगान् उधिरप्रतिग्धान् न चैतद्विमः न चैतद्विमः कतरो गरीयो यद्वा जयेम यदि वा नो यजयेयुः यानेव हत्वा नाजिजीविषामस्ते अवस्थितः प्रमुखे धातराष्ट्रः कार्पण्यदोषो उपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः यश्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममाप्नुदद्यात् यशोकम् उच्चोषणम् इन्द्रियाणाम् अवाप्य भूमा सपत्नवृद्धम् राज्यं सुराणाम् अपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन् इव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः श्रीभगवानुवाच अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश भाषसे गतासून् आगतासूंश्च नानुशोचन्ति पण्डितः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति
मात्र स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायनो नित्यस्तां सुष्यसु भारत यं हि यं हि व- यं हि वथन्यते ते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोमतत्त्वाय कल्पते न सतो विद्यते भावो न भावो ततः उभयोरपि दृष्टोऽन्तस्त्वम् अन्योस् तत्त्वदर्शिभिः अविनाशि तु तत्विद्धि येन सर्वम् इदं ततं विनाशम् अव्यस्यस्य न कश्चित् कर्तुम् अर्हति अन्तवन्त इमे देहा निस्युक्तः शरीरिणाः अनाशिनो अप्रमेयस्य तस्मादुदस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं या एनं जम अव्ययम् कथं स पुरुषः पार्थ कं घात्यति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकाः न चैनं क्लेदयन्त्यापो न शोषयति मारुताः अच्छेद्योऽयम् अदायोऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणु अचलोऽयं सनातनः अवक्तोऽयम् अचिन्त्योऽयम् अविकार्यमुच्यते तस्मादेवं विदित्वैनं नानुशोचतुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहारे अर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनानि वा तत्र का परिदेवना आश्चर्यवत् पश्यति आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्भुति तथैव चान्यः आश्चर्यवत् मै आश्चर्यवच्चैनं मन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न तं शोचितुमर्हसि सर्वधर्मम् अपि चावेक्ष्य न विकम्पितुमर्हसि धर्माद्धियुद्ध च श्रेयो अन्यत् क्षत्रियस्य न विद्यते यदृच्छाप्तोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमिदृशम् अथ चैत्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथिष्यन्ति ते अव्ययाम् सम्भावितस्य च कीर्तिर्मरणात् अतिरिच्यते भयाद्रणादु परतं मंस्यन्ते त्वां महारथः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश बहुना वदिष्यन्ति तवाहितः निन्दस्तव सामर्थ्य ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःख समे कृत्वा लाभ लाभौ जया जयो ततो युद्धाय युज्यस्व नयनं नयनं पापमिवाप्स्यसि एषा ते भीता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पम् अपस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकः कुरुनन्दना बहुशाखा ह्यनन्ताश्च बुद्ध्यो अव्यवसायिनाम् या इमां पुष्पितां वाचं प्रवदन्त विपश्चितः वेदवार्धापका वेदवा वेदवादरतः पार्थ नान्यदस्थितिवादिनः कामात्मनः स्वर्गपरा जन्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यसक्तानां दयावृतचेतसां व्यवसायात्मिका बुद्धिः समाधो न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यवर्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानार्थ उत्पाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्यवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्मा ते सङ्गस्तु कर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्धयो समो भूत्वा समत्वं योग उच्यते दुरेण हि अपरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणम् अन्विच्छ कृपणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम्
कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्म बंधन विनिर्मुक्तः पदं गच्छन् अनामयम्। यदा ते मोह कलिलं बुद्धिर् अव्यर्तितर्षति तितर्षति तदा गन्तासि निर्वेदं श्रोतवस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावः चला बुद्धिस्ता योगम् अवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्य केशव स्थितिः किं प्रभाषेत किमासीत् व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः चित्तवगस्तदुच्यते। दुःखेषु अनुद्विग्नमनः सुखेषु विगतस्पृहा वीतरागभयाक्रुद्धः स्थितिर्मुनिरुच्यते। यः सर्वत्रान् स्नेहस्य तत्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्मो अङ्गानि वा सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जमरसोपस्य परं दृष्ट्वा निवर्तते। ततो हि अपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधादौ हि सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृति भ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागदेशविमुक्तैस्तु विषयनि विषयनि इन्द्रियश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्य उपजायते प्रसन्नचेतसो हि आशु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिर्युक्ति नास्ति नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभाव्यतः शान्तिर् अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनो अनुविधीयते तदस्य हरति प्रज्ञा वायुर्नाव इमाम्भसि। तस्मादस्य तस्मादस्य महाबाहो निर्गहितानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। आपूर्ण्यमानम् अचलं प्रतिष्ठं समुद्र आपः प्रविशन्ति यद्वत् तद्वत् कामा यं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहा निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नयनं प्राप्य विमुह्यते स्थित्वा स्याम् अन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। ये दूसरा अध्याय समाप्त हुआ। तीसरा अध्याय। श्रीमद् भगवद गीता अध्याय 3। अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजसि केशव। व्यामिश्रेणेन व्यामिश्रेणेन वामिश्रेणेव वाक्येन बुद्धिं मोहसीव मे तदेकं वद निश्चित्य यन् श्रेयः आप यन् श्रेयोऽहम् आप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत् अकर्मकृत् कारते हि अवशः कर्म सर्वैः प्रकृतिजैर्गुणैः। कर्मेण्यानि संयम्य या आस्ते मनसा स्मरण इन्द्रियार्थानि मूढात्मा मिथ्याचारः स उच्यते। यस्तु इन्द्रियाणि मनसा नियम्या आरभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो हि अकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येत अकर्मणः। यज्ञार्थात् कर्म अन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर
स यज्ञः प्रजः सृष्ट्वा पुरोवाच प्रजापतिः अनेन पशविष्यध्वम् एष वो इष्टकामधुक् देवान् भाव्यता तेन ते देवा भावयन्तु युवः परस्परं भावयन्तः श्रेयः परं वाप्स्यथ इष्टान् भोगान् इह वो देवा दास्यन्ते यज्ञभावितः तद्दैर्तान् प्रदायेभ्यो यो भुङ्क्ते तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते त्वघं पापा ये पचन्त आत्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्त्य यत् अतिः यः आय अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्तो आत्मरतिर् एव स्यात् आत्मतृप्तश्च मानवः आत्मन्य एव च सन्तुष्टं तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः तस्मात् असक्तः सत्तं कार्यं कर्म समाचर असक्तो हि आचरन् कर्म परम् आप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रह अमेवापि सम्पश्यन् कर्तुम् अर्हसि यद् यद् आचरति श्रेष्ठ तत्तदेव तरो जनः स यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तं नान नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि हि एहं न वर्तेव्यं जातु कर्म अतीन्द्रियै अतीन्द्र जातु कर्म अतीन्द्रितः मम वर्तमानुवर्तन्ते मनुष्यः पार्थ सर्वशः उत्सिदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्तस्याम् उपहन्याम् इमाः प्रजाः सक्तः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा शक्तश्चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जो यशेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणे कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते तत् तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुण गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढः सज्जन्ते गुणकर्मसु तान् अकृत्स्नविदो मन्दान् कृत्स्नभिन्ना विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर् निर्ममो भूत्वा युद्धस्व विगतज्वराः ये मे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः यत्त्वेतत् अभसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् अचेतसः सदृशं चेष्टते स्वास्यः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियास्यार्थे रागद्वेषौ व्यवस्थितौ द्योर्नवशम् आगच्छेत् तौ हि अस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मेण धनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथा केन प्रयुक्तोऽयं पापं चरति पूरुषाः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एषा क्रोध एषा रजोगुणसमुद्भवः महाशनो महापाप्मा विद्ये एनम् इह वैरिणम् धूमेन म्रियते वह्निर्यथादर्शो मलेन च यथो यथोल्बेनावृतो तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतर्विमोह्यत एषा ज्ञानम् आवृत्य देहिनां तस्मात् त्वम् इन्द्रियाण्याद्यौ नियम्य भरतर्षभ पापमानं प्रजहि एनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः
एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्माना संस्तभ्य आत्मानम् आत्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे। तीसरा अध्याय समाप्त हुआ। चौथा अध्याय। श्रीमद् भगवद गीता अध्याय 4। श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् वस्वान् मनवे प्राह मनुर्विश्वाके अब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सा कालेन ह्य महता योगो नष्टः परन्तप। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः वक्तुषि मे सखा चेति रहस्यमि एतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव च अर्जुन तान्य अहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः तत्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतराग भया क्रोधा मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागतः ये यथा मां प्रपद्यन्ते तथैव भजाम्यहम्। मम वर्तमानुवर्तन्ते मनुष्यः पार्थ सर्वशः कांक्षतः कर्मणां सिद्धिं यजन्ति इह देवतः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य अकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इमाम्योऽभिजानाति कर्मभिर्न सबध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किम अकर्मेति कवयोप्य अत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। कर्मणो हि अपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्य अकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्ण कर्म कृत्। यस्य सर्वे समारंभाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्मणाम् कर्माणं तम आहु पंडितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्य अभिप्रवृत्तोऽपि नैव किंचित् करोति सः निराश्रयचित्तात्मा त्यक्त सर्वपरिग्रहाः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समासिद्धावसिद्धौ च कृत्वापि न निबध्यते। तथा संगस्य मुक्तस्य ज्ञानावस्थितचेतसाः यज्ञाय चरतः कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यं ब्रह्म कर्म समाधिना। एवमेव परे यज्ञं योगिनः पर्युपासते ब्रह्माग्नाम् अपरे यज्ञं यज्ञेनैवोपजुह्वति। श्रोत्रादीनेन्द्रियाण्यान्ये संयमाग्निषु जुह्वति शब्दादीन् विषयान् अन्य इन्द्रियाग्निषु जुह्वति। सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नौ जुह्वति ज्ञानदीपिते। द्रव्ययज्ञासु तपोयज्ञा योगयज्ञासु तथा योगयज्ञासु तथा परे स्वाध्याय ज्ञानयज्ञाश्च यतयः संशितव्रतः। अपाने जुह्वति प्राणं प्राणे पाने प्राणे अपानं तथा परे प्राणापान गति रुद्ध्वा प्राणायाम परायणः अपरे नियताहारः प्राण प्राणेषु जुह्वति। सर्वेभ्य एते यज्ञविदो यज्ञक्षपित कल्मषाः यज्ञशिष्टामृत भुजो यान्ति ब्रह्म सनातनम्। नायं लोकोऽस्ति अयज्ञस्य कुतोऽन्यः कुरु सत्तमा। एवं बहुविधा यज्ञा विदिता ब्रह्मणो मुखे कर्मजान विदितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमयाद् यज्ञाच् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया
दीक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान शेषाणि द्रक्ष्यस्य आत्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं प्लवेनैव वर्जिनं सन्तरिष्यसि यथेधांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञान अग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धिः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च अज्ञश्च अश्रद्धधानश्च संशय आत्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां योगसन्न्यस्तकर्माणां योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृतस्थं ज्ञानासिनात्मनः चित्वैनं संशयं योगम् अतितुष्टित भारत हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। चौथा अध्याय समाप्त। पांचवा अध्याय। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयस्करावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगौ पृथक् बालः प्रवदन्ति न पण्डिताः एकम् आस्थितः सम्यक् उभयोर्विन्दते फलम् यस्साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखम् आप्तुम् अयोगताः योगयुक्तोन्मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपश्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मणाधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रम् इवाम्भसा कायेन मनसा बुद्धया कैवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिम् आपनोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्यन्न कारयन् नाकृत्व नाकृतत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतिं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानिना तु तज्ज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम् तद्बुद्धेस्तदात्मानस्तन्निष्ठाः तत्परायणः गच्छन्ति पुनरावृत्तिम् ज्ञानेन ज्ञानानि ज्ञान अनिर्धूर्तकल्मषः विद्यावान् विद्याविनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडितः समदर्शिनः इहैव तैर्जितः सर्वो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः न प्रहस्येत् प्रियं प्राप्य न द्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखं क्षयम् अश्नुते ये हि सम्पर्शजा भोगा दुःखयोगेन एव ते आद्यवन्तन्त कौन्तेयः न तेषु रमते बुधः
शक्नो शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरात्मा योऽन्तः सुखोऽन्तर आरामस् तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषः छिन्नद्वैधाः यदात्मानः सर्वभूतहिते रतः कामक्रोधविमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनः स्पर्शान् कृत्वा बहिर्बाह्याश्चक्षुश्चैवान्तरे भ्रुवौ प्राणपानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणाः विगतेच्छाभया क्रोधो यः सदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे हरे। पांचवा अध्याय समाप्त। छठा अध्याय। श्रीमद् भगवद गीता अध्याय 6। श्री भगवान उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च नानिरग्निर्न चाक्रियः यः सन्न्यासम् इति प्राहुर्योगं तं विद्धि पाण्डव न हि असन्न्यस संकल्पो योगी भवति कश्चन मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हि नेन्द्रियार्थेषु न कर्मसु अनुषज्यते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते उद्धरेत् आत्मनात्मानं नात्मानम् अवसादयेत् आत्मेव हि आत्मनो बन्धुरात्मेव रिपुरात्मनः बन्धुरात्मान बन्धुरात्मानत्मनस्तस्य येन आत्मेव येन आत्मैवात्मना जिताः अनात्मनः तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् चितात्मनः प्रशान्तस्य परमात्मा समाहिताः शीतोष्णसुखदुःखेषु तथा मानपमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इति उच्यते योगी समलोष्ट्राश्मकाञ्चनः सुहृन्मित्रारे उदासीना मध्यस्थद्वेष बन्धुषु साधुषु अपि च पापेषु समबुद्धिर्विशिष्यते योग युञ्जीत सत्तम् आत्मानं रहसि स्थिताः एकाकी यत चित्तात्मा निराशिर अपरिग्रहाः शुचौ देशे प्रतिष्ठाप्य स्थिरम् आसनमात्मनः नात्य उच्छ्रितं नाति नीचं चैलाजिन कुशोत्तरम् ततेक्राग्रं मनः कृत्वा यत् चितेन्द्रियः क्रियाः उपविश्यासने युञ्ज्यात् योगम् आत्मविशुद्धये समं कायाशिरो ग्रीवं धारयन् अचलं स्थिराः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतेभिर् ब्रह्मचारी वृत्ति स्थिताः मनः संयममच्चित्तो युक्त आसीत् मत्परः युञ्जन् एवं सदात्मानं योगी नियतमानसाः शान्तिं निर्वाणं परमां मत संस्थानमधिगच्छति नात्य अश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नुताः न चाति स्वप्नशीलस्य जाग्रतो नैव च अर्जुन युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्य एवावतिष्ठते निःस्पृहा सर्वकामेभ्यो युक्त इति उच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमस्मिता योगिनो यत चित्तस्य युञ्जतो योगमात्मनः यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखम् आत्यन्तिकं यत्तत् बुद्धिग्राह्यम् अतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तद्धं विद्या दुःखसंयोगा वियोगं योगसंज्ञितम् सनिश्चयेन योग सनिश्चयेन योक्तव्यो सनिश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा संकल्प प्रभवान कामास् त्यक्त्वा सर्वान् अशेषतः मनसेवेन्द्रियग्रामं नियम समन्ततः शनैरुपरमेद् बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत्
यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो नियमेतत् आत्मन्यम् एवं वशं नयेत् प्रशान्तमनसं हि एनं योगिनं सुखमुत्तमं वेत्ति शान्तरजसं ब्रह्मभूतम् अकल्मषम् युञ्जनेवं सदात्मानं योगी विगतकल्मषाः सुखेन ब्रह्म संस्पर्शम् अत्यन्तसुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि इक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि सा च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजते एकत्वमास्थिताः सर्वथा वर्तमानोऽपि सा योगी मयि वर्तते आत्मोपमन्ये आत्मोपमयेन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः सामेन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायुरिव दुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेन वैराग्येण च गृह्यते अस असंयात् असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुम् उपायताः अर्जुन उवाच अयति हि श्रद्धयोपेतो योगात् चलति मानसाः अप्राप्य योग संसिद्धिं काम गति कृष्ण गच्छति तच्चिन्नोभ्य विभ्रष्टस् छिन्नाभ्रम इव नश्यति अप्रतिष्ठो महाबाहो विमूढ़ो ब्रह्मणः पति एतन्मे संशयं कृष्ण छेत्तुम् अर्हस्य अशेषिताः त्वदन्यः संशयस्यास्य छेत्ता न हि उपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यं कृतां लोकान् उषित्वा शाश्वती समाः शुचिनां श्रीमतां गेहे योगो भ्रष्टो विजायते अथवा योगिनामेवाकुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जनम इयद् ईदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं तत ततो भूयः संसिद्धौ कुरु नन्दन पूर्वभ्यासेन तेनैव ह्रियते हि अवशोऽपि सः जिज्ञासुन् अपि योगस्य शब्द ब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषाः अनेक जन्म संसिद्धिस्ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकाः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भव अर्जुन योगिनामपि सर्वेषां मद्गतेनन्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे छठा अध्याय समाप्त। एक सेकंड दीजिएगा। अध्याय 7 श्लोकमाङ्के श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु सो ज्ञानं तेऽहं ठीक है। ज्ञानं तेऽहं संविज्ञानम् इदं वक्ष्यामि शेषतः यज्ञात्वा नेह भूयोऽन्यज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चित् यत् सिद्धये यततामपि सिद्धानां कश्चिन्मां विद्धि तत्त्वतः भूमिरपो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारिति मे भिन्ना प्रकृतिरष्टधा अपरेयम् इतस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनिनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वम् इदं प्रोतं सूत्रे मणिगण इव रसोऽहमप्सु कौन्तेय प्रभास्मि सूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्
बुद्धिर्बुद्धिर्तम बुद्धिर्बुद्धिर बुद्धिर्बुद्धिम तमास्तु बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागाविवर्जितं धर्माविरुद्ध भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसश्च ये मत्त एवेति तान् विद्धि न त्वं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वम् इदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् देवी एषा गुणमयी मम माया दुरत्यया मामेवायि प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढः प्रपद्यन्ते नराधमः मायया अपतज्ञान आसुरं भावमाश्रितः चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानिनित्युक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनुत्यर्थम् अहं स च मम प्रियाः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वम् इति स महात्मा सुदुर्लभः कामस्ते स्थिरहितज्ञानः प्रपद्यन्ते अन्यदेवताः तं तं नियममास्थाय प्रकृतया नित्यः स्वया प्रकृते नियतः स्वया यो यां यां तनुं भक्ता श्रद्धया श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् स तया श्रद्धया तस्य राधानम् इहते लभते च ततः कामान् मय्येव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत् अल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यते मां बुद्धयः परं भावम् अजानन्तो माम् अव्ययम् अनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृताः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वद्गतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। सातवां अध्याय समाप्त। आठवां अध्याय। आठवें अध्याय का नाम है भगवत प्राप्ति। आठवां अध्याय श्लोक एक। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं पुत्र देहि अस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावो अध्यात्म उच्यते भूतभावोद्भव करो विसर्गः कर्म संज्ञिताः अधिभूतं क्षरो भावः पुरुषाशादिदैवतम् अधियज्ञोऽहम् एवात्र देहे देहभृताम्बर अन्तकाले च मामेव स्मृत्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं तजन्ते अन्ते कलेवरं तं तमेवेति कौन्तेय सदा तद्भावभाविताः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयि अर्पितमनो बुद्धिर्मामेव शस्य असंशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परं परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अरोण अणियान् समम् अनुस्मरेद यः। कैसे नहीं। कविं पुराणम् अनुशासितारम् अनोर अणियां स्म अणि अणोर अणियां स्म अनुस्मरेद यः
सर्वस्य धातारम् अचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणम् आवेश्य सम्यक् सतं परं पुरुषम् उपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यत्यो वीतरागः यदिच्छन्तो ब्रह्मचरं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्धन्यार्धात् मूर्धन्यार्ध्यात्मनः प्राणम् आस्थितो धारणाम् ओम इति एकाक्षरं ब्रह्म व्याहरन् माम् अनुस्मरन् यः प्रयाति तजन्देहं स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनाः मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्म भुवनात् लोकः पुनरावृत्तिर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते हरारो ते ते होरात्र विदो जनः अव्यक्ताद् व्यक्तयः सर्वः प्रभवन्ते प्रभवन्ते हरागमे रात्रयागमे प्रलीयन्ति तत्र वै वक्त संज्ञके भूतग्रामः स एवायं भूत्वा प्रलीयते रात्र आगमे वशः पार् रात्र आगमे वशः पार्थ प्रभवन्त हरागमे परस्तस्मात् तु भावन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नशयत्सु न विनश्यति अव्यक्तोऽक्षर हि अव्यक्तोऽक्षर इति उक्तस्तमाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्व अनन्यया यस्यान्तं स्थानि भूतानि येन सर्वम् इदं ततम् यत्र काले अनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्म विदो जनः धूमो रात्रिस्तथा कृष्णा षण्मासा दक्षिणायनम् तत्र तत्र चांद्र माफ कीजिएगा वो थोड़ा सा नेट का इशू हो गया था। हाँ। धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्ल कृष्णे गतिः एते जगतः शाश्वते मते एकया याते अनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदे वेदेषु यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपेति चाद्यम् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। आठवां अध्याय समाप्त। तो नौवां अध्याय पढ़ेंगे। नौवें अध्याय का नाम है परम गुह्य ज्ञान। अथ नौ अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्यामि अनसूयवे ज्ञानविज्ञानसंहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धानः पुरुषः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्ध्मनि मया तदमिदं सर्वं जगत् अव्यक्तमूर्तिना
मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थिताः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र भो महान् तथा सर्वाणि भूतानि मत्स्थानि उपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्प कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहम् प्रकृतिं स्वां वष्टभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवशं प्रकृतिर्वशात् न च मां तानि कर्माणि निबधन्ति धनञ्जय उदासीनवत् आसीनम् असक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते स चराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावम् अजानन्तो मम भूतमहेश्वरम् मोहाशामोहकर्माणो मोहज्ञानाविचेतसः राक्षसीम् आसुरीं चैव प्रकृतिं मोहनिष्ठिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्ते अनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कर्तुरहं यज्ञः स्वधाहं स्वधाहम् अहम् औषधम् मन्त्रोऽहं मन्त्रोऽहम् एवाच्यम् अहम् अग्निरहं हुतम् पिताहमस्य जगतो माता पितामहः वेद्यं पवित्रम् ओङ्कारं ऋक्साम यजुरेव च गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यह अहं वर्षं निगृहाणम् उत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहं सदसच्च अहम् अर्जुन त्रैविद्या मां सोपम त्रैविद्या मां सोमपः पूत पापा त्रैविद्या मां सोमपा पूत पापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यानि दिवि देवभोगान् तं ते भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मृतलोकं विशन्ति एवं त्रयी धर्मम् अनुपपन्ना गतागतं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽपि अन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्ति अविधिपूर्वकम् अहं हि सर्वज्ञानाम् अहं हि सर्वज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति अशञ्चन्ति ते यान्ति देवव्रता देवान् प्रत्ययान्ति पृतव्रताः भूतानि यान्ति भूतेच्च यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तिरुपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि दासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेव मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो माम् पश्यसि समोहं सर्वभूतेषु न मे द्वेष्टोऽस्ति न प्रियाः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् वचतो हि सः क्षिप्रं भवति धर्मात्मा शाश्वशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्ता प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि सुरपापयोनयः स्त्रियो वैश्या तथा शूद्रस्तेऽपि यान्ति परां गतिम् किं पुनर्ब्रह्मणः पुण्या भक्ता राजर्षयस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मां वैश्यस्य युक्तैत्वम् आत्मानं मत्प्राणायणः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमो अध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। नौवा अध्याय समाप्त। एक सेकंड दीजिएगा, चार्जिंग पे लगाता हूँ लैपटॉप। हरे कृष्णा। 10वां अध्याय। श्री भगवान उवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकामया
न मे विदुः सुरगणः प्रभवं न महर्षयः। अहम् आदिर्हि देवानां महर्षीणां च सर्वशः। यो मां जन्म आदीन् यो माम् अजन्म आदीन् आदिं च वेत्ति लोकमहेश्वरम्। असम्मूढा समर्थेषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानम् असम्मूढा क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावो भयं च भयमेव च। अहिंसा समता तुष्टिस्तपोदानं यशो यशः। भवन्ति भावभूतानां मत एव पृथग्विदः। महर्षया सप्तपूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमाः प्रजाः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। सो विकल्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां मूढा भावसमन्वितः। मच्चित्ता मद्गतः प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सुखयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थमहज्ञा अहम् अज्ञानजं तमः नाशात्म नाश्यात्म नाश्यात्म नाशम्य नाश्यात्माद्भावस्तोज्ञानदीपेन भासुतः। नाश्य नाश्याम् आत्मभावस्तो ज्ञानदीपेन भास्वतः। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम्। अहुस् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नादसता असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वम् एतद्ऋतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देव न दानवः स्वयं एवात्मानमात्मानं वेत्थ त्वं पुरुषोत्तम। भूतभावन भूतेश देवदेव जगत्पते व्यक्तुम् अर्हस्य शेषेण दिव्या हि आत्मविभूतयः। याभिर्विभूतिभिर्लोकान् इमांस्त्वां वा व्याप्य तिष्ठसि। कथं विद्याम् अहं योगिंस् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तयोऽसि भगवन्मया विस्तीर्णात्मनो योगं विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या हि आत्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। अहम् आत्मा गुडाकेश सर्वभूताशयस्थितः। अहम् आदिश्च मध्यं च भूतानामन्त एव च। आदित्यानाम् अहं विष्णुर्ज्योतिषां रविरंशुमान् मरुचिर्मरुतामस्मि नक्षत्राणाम् अहं शशि। वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः। इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना। रुद्राणां शङ्कराश्चास्मि वित्तेषो यक्षरक्षसाम् वसूनां पावकाश्चास्मि मेरुशिखरिणामहम्। पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं। सेनानीनाम् अहं स्कन्दः सरसाम् अस्मि सागरः। महर्षीणां भृगुरहं गिरांस्मि एकमक्षरम्। यज्ञानां जपयज्ञोऽस्मि आवराणां हिमालयः। अश्वत्थाः सर्ववृक्षाणां देवर्षीणां च नारदः। गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। उच्चैश्रवस्मश्वानां उच्चैश्रवस्मश्वानां विद्धि मां मृत्ततोद्भवम्। ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। आयुधानाम् अहं व्रजम् धेनूनाम् अस्मि कामधुक्। व्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः। अनन्तश्चास्मि नागानां वरुणो यादसामहं। पितॄणाम् पितॄणाम् अर्यमा चास्मि यमः संयमतात्महम्। प्रह्लादशास्मि दैत्यानां कालः कल्यतामहम्। मृगाणां च मृगेन्द्रोऽहं वैन् वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहम्। शशाणां मकरश्चास्मि स्रोत्रसाम् अस्मि जाह्नवी।
सर्गाणाम् आदिरन्तश्च मध्यं चैव अमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवददात्महम् अक्षराणाम् अकारोऽस्मि अक्षराणाम् अकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो हाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिः श्रीवाक्यश्च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत्सां तथा साम्नां गायत्री छन्दसामहं मासानां मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम् अभयं व्यासः कवीनां कुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषिताम् मौनं चैवास्मि गुह्यानां ज्ञानं वदामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान्मया भूतं चराचरम् नान्तोऽस्मि मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्ता विभूतेर्विस्तरो मया यद् यद्विभूतिं मतसत्त्वम् यद्विभूतिं मत्सत्त्वं श्रीमदूर्जितमेव च वा श्रीमदूर्जितमेव वा तद्देव वावगच्छत्वं मम तेजोशसम्भवम् अथवा बहुनेतेन किं ज्ञातेन त्वमर्जुन विष्टभ्या अहम् इदं कृत्स्नम् एकांशेन स्थितो जगत् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे हरे 10वां अध्याय समाप्त 11वां अध्याय 11वां अध्याय एक सेकंड लीजिएगा माफ कीजिएगा थोड़ा सा अर्जुन उवाच मदुग्र मदनुग्रहाय परमं गुह्यम् अध्यात्मसंगितं यद्वोक्तं यद्व्योक्तं वचस्तेन मोहोऽयं विगतो मम भाव भावप्ययो हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष महात्म्यम् अभिचाव्ययम् एवम् एतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुम् इच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया दृष्टुम् इति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानम् अव्ययम् श्रीभगवान् वाच पश्य मे पार्थरूपाणि शतशो अथ सहस्रशाः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहून् दृष्टपूर्वाणि पश्यश्वर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्चात् सचराचरं मम देहे गुडाकेश द्रष्टुमिच्छति न तु मां शक्यसे द्रष्टुं नयनेव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयमास पार्थाय परं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्यभरणम् दिव्यानेकोद्यत्यायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धान् लेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम् दिवि सूरसहस्रस्य भवेद्युत्थिता यदि भासत् सदृशी स स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तम् अनेकदा अपश्येदेवस्य शरीरे पाण्डवस्तदा
तथा सा विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिर्भाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थम् ऋषींश्च सर्वानुरगांश दिव्यान् एकबाहूदरवक्त्र नेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तुवादिं पश्यामि विश्वेश्वर विश्वरूप किराटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिम् अप्रमेयम् त्वमक्षरं परं वेदित्वं त्वमक्षरं परं वेदित्वं त्वमस्य विश्वस्य परं निधानम् त्वमक्षरं परं वेदित्वं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे आदिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताशवक्त्रम् स्वतेजसा विश्वम् इदं तपन्तम् या वा पृथिव्योरिदमन्तरं हि व्याप्तं तु एकेन दशश्च सर्वः दृष्ट्वाद्भुतं रूपमुगम् दृष्ट्वाद्भुतं रूपम् उग्रं त्ववेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घा विशन्ति केचित् केचिद्भीतः प्राञ्जलो गृह्णन्ति स्वस्ति युक्ता महर्षिः सिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्राद्या वसवो ये च साध्या विश्वैश्विनो मरुतः सोमपाश गन्धर्वशा गन्धर्वक्षासुरसिद्धसङ्घा गच्छन्ति त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुपत्र नेत्रं महाबाहु बहुबाहुरूपादं बहुधरं बहुदृष्टा करालं दृष्ट्वा लोकात् प्रव्यथितात् हाहं नभः स्पृशं दीप्तम् अनेकवर्णं व्याताननं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रविथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु करालानि च ते मुखानि दृष्ट्वैव कलान्दस्सन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास मे च त्वां धातराष्ट्रस्य पुत्रः सर्वे सहैवा पानिपलांसपालसङ्घैः भीष्मो द्रोणः सूत्रपुत्रस्तथासो साहसं दीयैरपि योधमुख्यैः वक्त्राणि ते त्वर्माणा विशन्ति दृष्टान्तरालानि भयानकानि केचिदुलग्ना दशान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः नदीनां भवो अम्बुवेगः समुद्रमेवाभिमुखा द्रवन्ति तथा त्वामि नरलोकवीरा विशन्ति वक्त्राणि अभिविज्वलन्ति हा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगः तथैव नाशाय विशन्ति लोका वापि वक्त्राणि समृद्धवेगः ग्रसमानः समन्ताल् लोकान् समग्रान् वदने ज्वलद्भिः तेजो तेजोभिरापूर्य जगत् समग्रम् आशस्तवोग्रः प्रतपन्ति विष्णु आख्याहि मे को भवानुग्रूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रबद्धो लोकान् समाहर्तुम् इह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थितः प्रत्यनीकेषु योद्धः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुक्ष्व राज्यं समृद्धम्
मय्येवेते निहताः पूर्वमेव निमित्तमात्रं भव सर्वसाचिन्। पूर्णं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योद्धवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युद्धस्व जेतासि ऋणे सपत्नां। सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवः कृष्णं सगद्गदं भीतभीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकृत्या जगत्प्रहस्यत् अनुरच्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गः तस्माच्च तेने नम, नमेरन्महात्मन् गरीयसे ब्रह्मणो ब्रह्मणोऽप्यादिकत्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वामादिदेवः पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परं च धामं त्वया ततं विश्वम् अनन्तरूप आयुर् आयुर्यमोऽग्निर्विरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते सुसहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् अथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वे अनन्तवीर्यामि अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रभसंव्युत्तम हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थं सत्कृतोऽसि विहारशय्यान विहारशय्यासनभोजनेषु एकोऽथ व्यापच्युत तदक्षामये त्वाम् अहं प्रमेयम् आसि लोकस्य चराचरस्य त्वमस्य पूजश्च गुरुर्गरीयान् न तत्समोऽसत्य त्वत्समोऽसत्य अभ्यधिकः कृतोऽन्यलोकत्रये अप्यपतिं प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वाम् अहम् ईशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रिया प्रियादार्षि देवसोऽहम् दृष्टपूर्वं दृशतोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुम् अहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रभावो भव विष्णुमूर्ते श्रीभगवानुवाच या प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितम् आत्मयोगात् तेजोमयं विश्वम् अनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनेन न वेदयज्ञाध्ययनेन वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिर्ग्रहि एवं रूपः शक्यम् अहं निलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरम् इङ्गमं दृष्ट्वा रूपं घोरम् इदृक् व्यपेतभिः प्रीतमाना पुनस्त्वं तदेव मे रूपम् इदं प्रपश्य सञ्जय उवाच इति अर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वस्यामाश्च भीतमेनं कृत्वा पुनः सौम्य वपुर्महात्मनः अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तत्सौम्यं जनार्दन इदानीम् अस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्ट्वानसि यन्मम देवा अप्यस्य देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः
नाहं वेदेर्न तपसा नादानेन नादानेन न चेतया शक्य एवं विधो दृष्टुं दृष्टवानसि मां यथा भक्त्या त्वा अनन्यया शक्य अहम् अहम् एवं विधोऽर्जुन ज्ञातुं दृष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन् मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। 11वां अध्याय समाप्त। 12वां अध्याय। हरे कृष्ण। 12वां अध्याय। अर्जुन उवाच एवं सुततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरम् अव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मयि आवेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मतः। ये अक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गम अचिन्त्यं च कूटस्थम् अचलं ध्रुवम् सन्नियमेन्द्रियाग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशोऽधिकतरस्तेषाम् अव्यक्त आसक्तिचेतसाम् अव्यक्ता हि गतिर्दुःखं देहभद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मयि आवेशित चेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो माम् इच्छाप्तुं धनञ्जय अभ्यासेऽप्य असमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अथ अथ एतद् अपि अशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मभाम् श्रेयो हि अभ्यासाच्च ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरन् अनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः शमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः मयि अर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः यस्मान्नो दुचते लोको लोकानो दुचते च यः भयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षः सुचिर्दक्षः उदासीनो गतव्यथाः सर्वारंभ परित्यागी यो मद्भक्तः समे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् यः समे प्रियः समः शत्रौ च मित्रे च तथा मानपमानयोः शीतोष्ण सुख दुःखेषु समः संग विवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतम् इदं यथोक्तं पर्युपासते शतधाना मत्परमा भक्तास्तेतीव मे प्रियः हरे कृष्णा कृष्ण कृष्ण हरे हरे राम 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 हरे हरे। 12वां अध्याय समाप्त। सेकंड रुकिएगा। अध्याय 13। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रक्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते एतद्यो व्यथितं प्राहुः श्वेतज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिर्भिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतानि अहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दश
दशैकं च पञ्चचेन्द्रियगोचरः। इच्छा सुखं दुःखम् इच्छाद्वेषा सुखं दुःखं सङ्घातश्चेतनाधृतिः। एतच्क्षेत्रं समासेन सविकारम् उदाहृतम्। अमानित्वम् अदम्भित्वम् अहिंसा शान्तिराजवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अन अहङ्कार एव च जन्ममृत्युज्जरा व्याधि दुःखदोषानुदर्शनम् अनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्त्वम् नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु इष्टान् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिर्व्याभिचारिणी विविक्तदेशसेवित्वम् अर्तिर्जन संसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यत् अतोऽन्यथा ज्ञेयं यत् तत् प्रवक्ष्यामि यज्ञात्वा अमृतमश्नुते अनादिम् अनादिमत्परं ब्रह्म नासत्तन्नासद् नासत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतः पाणिपादं तत् सर्वतोषि शिरोमुखम् सर्वतः श्रुतिमल्लोक्य सर्वमावृत्य तिष्ठति सर्वेन्द्रिय गुणाभासं सर्वे इन्द्रिय विवर्जितम् असक्तं सर्वभृश्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरम एव च सूक्ष्मत्वात् तत् अविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तम् इव च स्थितं भूतभृतश्च तच्चेयं ग्रहशिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति चेतं हा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्ता एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्धि अनादिभावपि विकारांश गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गस्य सदसद्योनिजन्मसु उपदृष्टा अनुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चापि उक्तो देहेऽस्मिन् पुरुषः नरः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि नासाभूयो विजायते ध्यानेनात्मनि पश्यन्ति केचित् आत्मनमात्मना अन्यसाङ्ख्येन योगेन कर्मयोगेन चापरे अन्यत्वा एवमजानन्तः श्रुत्वान्यभ्यपासते तेऽपि चाति तरन्ते एव मृत्युं श्रुतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावर जङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विधि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठं परमेश्वरं विशनस्य अविनश्यन्तं या पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हिंस न हिंस्त्य न हीनस्त्य आत्मनात्मानं ततो याति परां गतिं प्रकृतिरेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मायम् अव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यथा प्राकाश्यते यथा प्राकश्यते एकः कृष्णं लोकम् इमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषः भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे 13वां अध्याय समाप्त। ये आनंद है। पानी पवित्र होती है। ठीक है। 14वां अध्याय। श्री भगवान उवाच
परम भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिम् इतो गतः इदं ज्ञानम् उपाश्रित्य मम साधर्म्यम् आगतः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्महद्योनिरहं बीजप्रदः पिताः तत्त्वं रजस्तम इति गुणः प्रकृतिस्वभावः स गुणाः प्रकृतिसम्भवः निबध्नन्ति महाबाहो देहे देहिनम् अव्ययम् तत्र सत्त्वं निर्म तत्र सत्त्वं निर्मत्वात् प्रकाशकम् अनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन न चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तस्मत्त्व अज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे संजति रजः कर्मणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे सञ्जयत्य उत रजस्तमश्च चाभिभूयः सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहस्मिन् प्रकाश उपजायते ज्ञानमिदा तदा विद्यात् विवृद्धं सत्त्वमिति उत लोभः प्रवृत्तिरारम्भः कर्मणाम् अशमः स्पृहा रजस् एतानि जायन्ति विवृद्धे भरतर्षभ अप्रकाशो अप्रवृत्तश्च प्रमादो मोह एव च तमस्य एतानि जायन्ति विवृद्धे कुरुनन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तम विदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वा संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानम् एव च ऊर्ध्वं गच्छति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान् अतित्रिन् देहि देहे समुद्भवान् जन्ममृत्युजरा दुःखे विमुक्तो अमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणान् एतान् अतीतो भवति प्रभो किम् आचारः कथं चेतां त्रीन् गुणान् अतिवर्तते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न दृष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावृतन्ते इत्येवं यो अवितिष्ठति निङ्गते समदुःखसुखः स्वस्थः समलोष्टाश्मकञ्च काञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मक संस्तुतिः मानवमानयोस्तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्येतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य अवसस्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे हरे। और अध्याय समाप्त। अध्याय पुनर्वाध्याय ऊर्ध्वमूल अधः शाखा ऊर्ध्वमूलम् अधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अदर् अधर्षोर्ध्वं प्रसृतास्तस्य अधर्ष अधश्चोर्ध्वं प्रसरस्तास् प्रसृतास्तस्य शाखा गुणप्रवृद्धविषयप्रवालः अधश्च मूल्यानुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके अरूपमस्येह ततोपलभ्यते नान्तो न चादिर्न स नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्ग
ततिमार्ग ततिमार्गतव्यम् ततः पदं तत् ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोष अध्यात्मनित्याभिनिवृत्तकामः द्वन्द्वैर्विमुक्तः सुखदुःखसङ्गैर्गच्छन्ति अमूढा पदमव्ययं तत् न तद्भासते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामं परमं मम ममेवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्य उत्क्राम शरीरं यद्वाप्नोति यच्चाप्य उत्क्रामतीश्वरः कृत्वैतानि संयाति वायुर्गन्धान् इवाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणम् एव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्ते आत्मन्यवस्थितं यतन्तो कृतात्मानो नैनं पश्यन्ति चेतसः यदादित्यगतं तेजो जगद्भासते अखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् कामाविश्य च भूतानि धारिम् अहम् ओजसः पुष्णामि चौषधिः सर्वः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम अन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदेश सर्वे रामेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् वायुमौ पुरुषो लोके शरश्चा शरश्चाक्षरेव च शरः सर्वाणि भूतानि कूटस्थो अक्षरुच्यते उत्तमः पुरुषस्त्वन्यः परमात्मा इति उदारतः यो लोकत्रयमाविश्य बिभर्ति अव्यय ईश्वरः यस्मात् यस्माक्षरम् अतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मिन् लोके वेदे च प्रथितः पुरुषः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेव असम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे हरे 15वां अध्याय समाप्त। थोड़ा सा एक सेकंड दीजिए। हरि बोल। श्री भगवान वाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगावस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायश्च तपोआर्जवम् अहिंसा सत्यम अक्रोधस्त्यागः शान्तिरपैशुनम् दया भूतवेषलोलुप्त्वं मार्दभीर्चापलम् तेजः क्षमाधृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीं भिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव त्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुरः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठन्ते जगद आहुरमी जगद आहुरनीश्वरम् अपरस्परं सम्भूतं किमनत् कामहैतुकम् एतां दृष्टिम् अवष्टभ्य नाष्टात्मानो अल्पबुद्धयः प्रभवन्ति उग्रकर्माणः ध्यायः जगतो अहितः काममाश्रित्य दुष्पूरं दम्भमानं दान्वितः मोहाद् गृहीत्वा सा मोहाद् गृहीत्वा सद्ग्रहान् मोहाद् गृहीत्वा सद्ग्राहान्
माफ कीजिएगा, फिर से पढ़ता हूँ। काममाश्रित्य दुष्पूरं दम्भमानम् अदान्वितः मोहात् गृहीत्वसाद्ग्राहान् प्रवर्तन्ते शुचिव्रतः चिन्ताम् अपरिमेयां च प्रलयान्ताम् उपाश्रितः कामुपभोग परमा एतावद् निश्चितः आशापाशतेर्बद्धः कामक्रोधपरायणः इहन्ते कामभोगार्थान् अन्यायेऽर्थान् संजयान् इदमद्य मया लब्ध इदम् इदमद्य मया लब्ध इमं प्राप्स्ये मनोरथम् इदमस्ति दमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर् हनिष्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी आढ्यो अन् आढ्योऽभिजनवानस्मि को कोऽन्यो अस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इतज्ञानविमोहितः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितः स्तब्धा धन्मानं धन्मानम् अदान्वितः यजन्ते नाम यज्ञस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रितः मामात्मपरदेहेषु प्रदिश्यन्तोऽभूसूयकः तान्नहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिमा क्षिपाम्य अजस्रम् अशुभान् आसुरीष्व एव योनिषु आसुरीं योगिनाम् आसुरी योगिना आसुरी योनिमापन्ना मूढा जन्मनि जन्मनि माम प्रापेव कौन्तेय ततो यान्त अधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशम आत्मनः द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्माद् एतत् त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचारितात्मनः श्रेयस्ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिम् अवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्यकारव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। पूर्वाध्याय समाप्त। पूर्वाध्याय। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्वितः तेषां निष्ठा तु का कृष्णा सत्त्वम् आहुरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धां योऽयं पुरुषो यो यश्रद्धा स एव सः अजन्ते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणांशान्ये यजन्ते तामसा जनः अशास्त्रविहितं घोरं तपन्ते ये तपो जनः दम्भा दम्भा अहङ्कार संयुक्तः कामराग बलान्वितः कर्षन्तः शरीरस्थं भूतग्रामं मचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदं मम शृणु आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनः रस्याः स्निग्धः स्थिरा हृद्या आहारः सात्विकः प्रियः कट्व लवणात्य उष्ण तीक्ष्ण रुक्ष विदाहिनः आहारा राजस्येष्टा दुःखशोकामयप्रदाः यातयामं ततरसं पूतिपर्षितं च यत् उच्छिष्टम् अपि चामेध्यं भोजनं तामसप्रियम् अफलकाङ्क्ष अफलकाङ्क्षिभिर्यो यज्ञो विधिजिष्टो ययुज्यते यष्टव्यमेवे यष्टव्यम् एवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थम् अपि चैव यत् इज्जते भरत श्रेष्ठ तं यज्ञं विधिराजसं विधिहीनम् विधिहीनं सृष्टान्नम्
मंत्रहीनम अदक्षिणम दक्षिणम श्रद्धा विरहितम यज्ञम तामसम परिचक्षते देवद्विज गुरु प्राज्ञ पूजनम शौचमार्जनम ब्रह्मचर्यम अहिंसा च शारीरम तप उच्यते अनुद्वेगकरम वाक्यम सत्यम प्रियहितम च यत् स्वाध्यायाभ्यसनं चैव वाङ्मय तप उच्यते। ये बता रहा है कि श्लोक को पाठ करना वाङ्मय मतलब वाणी की तपस्या हम लोग कर रहे हैं। मनः प्रसादः स्वामत्वं मौनमात्म विनिग्रहः भाव संशुद्धिर्तेत तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्र विधम न रहे अफल अफलाकांक्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारं मानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमम् अध्रुवम् मूढग्राहिणात्मनो यत् पीडया क्रियते तपः परस्योत्स्या परस् परस्योत्सादनार्थं वा तामसम् उदाहृतम् दातव्यम् इति यत् ध्यानं क्रियते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः दीयते च परिकृष्टं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसम् उदाहृतम् ॐ तत्सत् इति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विहितः पुरा तस्माद् ओम इति उदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिनां तदित्यन् अभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च त्रिविधः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येव ते प्रयुज्यते प्रशस्ते कर्माणि प्रशस्ते कर्मणि तथा सशब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदिति न चोच्यते कर्म चैव तदर्थीयं सदित्वे वा विधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च तत् कृतं च यत् असिद्धित् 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 असिद्ध्यत्य उच्यते पार्थ न च तत्प्रेत्य नो इह हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। प्रभाध्याय समाप्त। तक आखिरी अध्याय भागवत है। हरि बोल। 18वां अध्याय। संन्यासस्य महाबाहो तत्त्वम् इच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् पृथक् केशि निषूदन काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफल त्यागं प्राहुस्त्यागं विचक्षणः त्याज्यं दोषवदित्येके कर्म प्राहुर्मणिषिणः यज्ञदानतपः कर्म न त्याज्यम् इति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुष व्याघ्र त्रिविधा संप्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कारमेव तत् यज्ञदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानि हि मे पार्थ निश्चितं मतमुत्तमम् नियतस्तु सन्न्यासः कर्मणो नोपपद्यते मोहः तस्य परित्यागस्तामसः परिकीर्तितः दुःखमित्वेव यत्कर्म कायक्लेशभयात् भयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्वेव यत्कर्मं नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः न द्वेष्टि कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माणि शेषतः यस्त्वं कर्मफलत्यागी स त्यागेत्य विधीयते अनिष्टमिष्टमिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पश्- पञ्चितानि महाबाहो कारणानि निबोध मे साङ्ख्यकृतान्ति प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः
पश्यत् अकृत बुद्धित्वान् न स पश्यति दुर्मतिः। यस्य नाहन्ततो भावो बुद्धिर्यस्य न लिप्यते, अथवापि स इमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना, करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः, रोचते गुणसङ्ख्याने यथावत् शृण्वतान्यपि। सर्वभूतेषु येनैकं भावम् अव्ययम् ईक्षते, अविभक्तं विभक्तेषु तज्ज्ञानं विद्धः सात्विकम्। पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान्, वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विधिराजसम्। यतु कृत्स्नं वदेकस्मिन् कार्ये सक्तम् अहेतुकम्, अदत्वार्थवदलपं च अतत्त्वार्थव अदलम् अदलपं च तत्तामसम् उदाहृतं, नियतं सङ्गरहितम् अरागद्वेषतः कृतम्, अफलप्रेप्सुना कर्म यत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासां तत्र तत्राजसम् उदाहृतम्। एक सेकंड दीजिएगा। अरे वो दूसरा नेट का इशू आ रहा है बार बार, कोई दिक्कत नहीं। हाँ तक पढ़ लिया, ना पढ़ना। नियतं संगरहितम् अरागद्वेषतः कृतम्, अफलप्रेप्सुना कर्म यत् सात्विकमुच्यते। यत्तु कामेप्सु न कर्म सहंकारेण वः पुनः क्रियते बहुलायासां तद्राजसम् उदाहृतम्। अनुबन्धं क्षयं हि हिंसाम् अनपेक्ष्य च पौरुषम्, मोहादारभ्यते कर्म यत्तत्तामस उच्यते। मुक्तसङ्गो अहं वादी धृत्युत्साहः समन्वितः, सिद्धि असिद्धिर्नोर्विक सिद्ध असिद्ध्योर्निर्विकारः, कर्ता सात्विक उच्यते। रागी कर्म फल प्रेप्सुर्लुब्धो हिंसात्मको शुचिः, हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्तः प्राकृतः स्तब्धः शठो नैष्ठिकोलसः, विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धिर्भेदं ततश्चैव गुणस्त्रिस्त्रिविधं शृणु, प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्ये भयाभये, बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी। यया धर्मम् अधर्मं च कार्यं च कार्यमेव च अय अयथावत् अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्मम् इति या मन्यते तमसा वृता, सर्वथान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। नित्यायया धारते मनः प्राणेन्द्रियक्रियाः, योगेन योगेनाभ्याभिचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्म कामार्थान् धृत्या धार्यते अर्जुन, प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चन्ति दुर्मेधा धृतिः सा पार्थ तामसी। सुखं त्विदानीं त्रिविधिं शृणु मे भरतर्षभ, अभ्यासाद् रमते यत्र दुःखान्तं च निगच्छति। यतदग्रे विषम् इव परिणामे अमृतोपमम्, तत्सुखं सात्विकीं प्रोक्तम् आत्मबुद्धिप्रसादजम्। विषेन्द्रियसंयोगात् यत्तद् अग्रे अमृतोपमम्, परिणामे विषम् इव तत्सुखं राजसं कृतम्। यदग्रे चानुबन्धने च सुखं मोहनमात्मनः, निद्रा आलस्य प्रमादोत्थं तत्तामसमुदाहृतम्। न तदस्ति पृथिव्यां वा दिवि देवेषु वः पुनः, तद्विकिं सत्त्वं जैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः। ब्राह्मण क्षत्रिय विशाम ब्राह्मण क्षत्रिय विशाम शूद्राणां च परन्तप, कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः। शमोदमस्तपः शौचं शान्तिराजमेव च, ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चापपलायनम्,
दानमीश्वर भावश्च शास्त्रं कर्म स्वभावजम् कृषि गोरक्षा वाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शुद्धस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः संसिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वम् इदं ततं स्वकर्मणा तमभ्यर्च स्वकर्मणा तमभर्च्य संसिद्धिं विन्दति मनः मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषम् अपि न त्यज्यते न त्यजते सहजं कर्म कौन्तेय सदोषम् अपि न त्यजेत् सदोषमपि न त्यजेत् सर्वारम्भ हि दोषेण धूमेनाग्निरावृतः धूमेनाग्निर्वावृतः असक्त बुद्धि सर्वत्र जितात्मा विगत स्पृहा नैष्कर्म संसिद्धिं परमां संन्यासेन अधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीनि विषयांस् त्यक्त्वा रागदेशो विदस्य च विभक्त सेवी लघ्वाशी यत् वाक्य काय मानसः ध्यान योग परो नित्यं वैराग्यं समुपाश्रितः अहंकारं बलं दर्पं काम क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूता प्रसन्नात्मा न शुचति न काङ्क्षति समा सर्वेषु भूतेषु मद्भक्ति लभते परां भक्त्या माम विजानाति यावनिच्छासि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विस्तृततरन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादात् अवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् उपाश्रित्य मच्चित्तः सत्तं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् गृह्यसि अथ चैतत्त्वम् अहङ्कारान् नाशोषसि भ्रंशसि यदहङ्कारमाश्रित्य मयोऽस्य इति मन्यसे मिथ्येष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धा स्वेन कर्मणा कर्तुं नेच्छसि येन मोहात् करिष्यस्य अवशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति रामय सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद् मया विमृशेतत् अशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढम् इति कुतो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामेवेश्यसि सत्यं ते प्रतिजानि प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्याय न भक्ताय कदाचन न चाशुशुषवे वाच्यं न च मां यो अभिसूयति य इदं परम य मद्भक्तेषु अभिधासति भक्तिं मयि परां कृत्वा मामेवैष्यति असंशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भवति न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च या इमं धर्मं सर्वाधमावेव ज्ञानयज्ञेन तद्तेनाहम् इष्टः स्यामिति मे मतिः श्रद्धावान् अनसूयश्च शृणुयाद् अपि यो नरः सोऽपि मुक्तः शुभालोकान् प्राप्नुयात् पुण्यकर्मणाम् केचिदेतच्छ्रुतं पार्थ एकाग्रेण चेतसा कश्चित् ज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टमोहः स्मृतिर्लब्धा तत्प्रसादात् मयाच्युता स्थितोऽस्मि तत्सन्देहः करिष्ये वचनं तव सञ्जय उवाच इति वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् अश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतम् अहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कश्यतः स्वयं राजन् संस्मृत्य संवादम् इममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तत्संस्मृत्य रूपम् अति अद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः
तत्र श्री विजयो भूतिर्ध्रुवानीतिर्मतिर्मम। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। इस प्रकार श्रीमद् भगवद गीता का पाठ पूरा हुआ। हरे कृष्ण। श्री प्रभुपाद की जय। अनंत कोटि वैष्णव की जय। जय। और कृपा है कि मैं प्रयास कर पाया। मैं प्रार्थना करता हूँ कि इस प्रयास से भगवान श्री कृष्ण, राधा रानी, प्रभुपाद जी और सभी सभी आचार्य, सभी वैष्णव प्रसन्न हों। हरे कृष्ण। श्री प्रभुपाद की जय।